ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमौ व्यवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरीक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्ष यो विदुः स कालेनेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवां मायतात्मया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवै यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मं नैति मामेति सोऽर्जुन। वीतरागभयक्रोधाः मन्मया माप्नुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। एथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्याकर्तारमव्ययम्। नामा कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्म कर्मा कर्मा कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतम्। किं कर्म कर्म कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तस्कृत्स्न कर्मकृत्। यस्य सर्वे समारम्भाः
कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवर्तोऽपि नैव किञ्चित् करोति सः निराशीर्यति चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभिसन्तुष्टः द्वान्द्वातीतो विमत्सरः समः सिद्धाविसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्मार्पणब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्ययोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्ततो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतस्य संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानागति रुद्ध्वा प्राणापानगति रुद्ध्वा प्राणायामापरायणाः अपरे नियताहाराः प्राणेषु जुह्वति सर्वेप्येते यज्ञविदाः यज्ञश्च पितकल्मषाः यज्ञशिष्टामृतभुजाः यान्ति ब्रह्म सनातनं न्यायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सततम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्तते ज्ञाने परिसमाप्यते तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानिनस्तथा
तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण दक्षयस्यात्मन्येतो दक्षयस्यात्मन्येथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वाज्ञानप्लवेनैव व्रजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रामिह विद्यते तत्स्वययोगसंसिद्धिः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतोन्द्रियः ज्ञानं परां शान्तिम् अचिरेणाधिगच्छति यज्ञाश्च श्रद्धधानश्च संशयात्मा विनश्यति न्यायलोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यास्तकर्माणां ज्ञानसञ्छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृस्तज्ञानासीनात्मनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। Nice recitation, Bhagini. Third sloka, fourth pada. रहस्यं हेतुदुत्तमम्. No. Again recite. रहस्यं हेतदुत्तमम्. Hetaduttamam. रहस्यं हेतदुत्तमम्. Yes. Fifth sloka, first pada. बहुनी मे व्यतीतानि. Now okay. Your main problem is Dirgha Raswa. Sixth sloka, first pada. अजोपि सन्नव्ययात्मा. Okay. Fourth pada. That is Sambhavamyatmamaya. Now okay. Ninth sloka, third pada. Ninth sloka. Third pada. त्यक्त्वा देहं पुनर्जन्मम्. Yes. Janmam na punarjanma. Oh, sorry. त्यक्त्वा देहं पुनर्जन्म. 10th sloka, second pada. मन्मया मामुपाश्रिताः. Yes. 11th sloka, first pada. एथा मां प्रपदन्. No. ये Yeah. यथा मां प्रपद्यन्ते. Yes. 13th sloka, first and fourth pada. चातुर्वर्ण्यं मया सृष्टम्. Fourth pada. विद्यया कर्ता.
again decide. Okay. Vidhyakartaramavvyayam. Yes, okay. 10th. 14th sloka, third and fourth pada. Iti mayobhijanati कर्मभिर्न स बध्यते. Yes. 16th sloka, first pada. किं कर्म किमकर्मेति. Okay. 20th sloka, third pada. First pada. Third pada. कर्मण्यभिप्रवर्ततोऽपि. Again decide. कर्मण्यभिप्रवर्ततोऽपि. कर्मण्यभिप्रवृत्तोऽपि. Sorry. 21st sloka, first pada, fourth pada. कुर्वन्. Okay. शारीरं केवल कर्म कुर्वन्नाप्नोति किल्बिषम्. Sorry, Bhagini, again decide. कुर्वन्नाप्नोति किल्बिषम्. Now okay. Be careful about Dirgha, Bhagini. Okay, 1 second. This 21 karmanya vipravartopi, correct? Prabri. Okay, karmanya vipravrittopi. Yes. Okay. 22nd sloka, third pada. Samasiddha visiddhau cha. Again decide. Samasiddhavasiddhau cha. Okay. 25th sloka, full decide. दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति. Yes, perfect. 26th sloka, first pada. श्रोत्रादीनिन्द्रियाण्येन्ये संयमाग्नि. Dirgha, Bhagini. श्रोत्रादीनीन्द्रियाण्येन्ये. Yes. Okay. संयमाग्निषु जुह्वति. 28th sloka, first pada and fourth pada. द्रव्ययज्ञस्तपोयज्ञाः. Drabbayagna, Dirgha, Bhagini. द्रव्ययज्ञा. Okay. द्रव्ययज्ञास्तपोयज्ञाः. Fourth pada. यतयः संशितव्रताः. Yes. 29th sloka, fourth pada. Fourth pada. प्राणायामपरायणाः. Yes. 30th sloka, second pada. सर्वेप्येते यज्ञविदः. Okay. प्राणेषु जुह्वति. Sorry. प्राणान् प्राणेषु जुह्वति. Third pada. सर्वेप्येते यज्ञविदः. Sorry. Sorry.
एते यज्ञविदः Marked it, Bhagini. 31st sloka, first pada and fourth pada. यज्ञशिष्टामृतभुजः Okay. Fourth pada? कुतोऽन्यः कुरु No. Kutonyak kuru sattama. कुतोऽन्यः कुरु No, सत्तम no, no. No, Bhagini. Kutonyak kuru sattama. कुतोऽन्यः कुरु सत्तम हाँ. कुतोऽन्यः कुरु सत्तम 34th sloka, first pada. तद्विद्धि प्रणिपा Na, ditvam is there. Tadvidhi. तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया 35th sloka, fourth pada. व्रजिनं सन्तरिष्यसि No, Bhagini. 35th. Fourth pada. द्रक्षयस्यात्मन् दक्षयस्यात्मन् Drakshayasyaatmanya. Listen, you see in your book and recite. You recite from third pada. Then it will come. येन भूतान्यशेषेण दक्षयस्यात्मन्यथो मयि. Okay, practice Bhagini, this one. 36 sloka full Bhagini. अपि चेदसि पापेभ्यः सर्वेभ्यः सर्वेभ्यः पापकृत्तमः. Continue. सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि. Okay. 38 sloka, second and third pada. पवित्रमिह विद्यते तत्स्वयै योग संसिद्धिः. Not siddhihi Bhagini, siddhaha. तत्स्वयै योग संसिद्धः. 39th sloka, first and second pada. श्रद्धावालभते ज्ञानं तत्परः संयतेन्द्रियः. 42nd sloka, third and fourth pada. तस्मादज्ञानसम्भूतं third and fourth pada Bhagini. चित्वैनं संशय योगम् अतिष्ठो. Okay. चित्वैनं संशय योगम् आतिष्ठोत्तिष्ठ भारत. Okay, Bhagini, practice Dirgha, Raswa, practice. Okay. Dhanyawada Bhagini. Dhanyawada. Namaste Bhagini. Yes, your mother is not saying properly. Yes. Namaste Bhagini. Namaste Bhagini. You start. Om Shri Paramatmane Namaha. Atha Chaturthodhyayah. Shri Bhagavanuvacha.
Jnana. ज्ञानकर्मसन्न्यासयोगः श्रीभगवानुवाच इमौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता Sorry योगो to नष्ट interrupt. Parent should be seen clearly. Can you come in the frame? Continue. योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्ववेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवैयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षतं कर्मणा सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति माय्योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पेष्यत् अकर्मणि च कर्म यः सबुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा
त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतः सङ्गस्य मुक्तस्य ज्ञानाविस्थतचेतसः चरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमिग्निषु जुह्वति शब्दादीन् विषयान्यन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशिवृतव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् जज्ञात् श्रेयान् द्रव्यमयाद्यज्ञात् जज्ञात् श्रेयान् द्रव्यमयाद्यज्ञात् अज्ञात् परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथे मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मासात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्त्वस्वयं योगी संसिद्धः कालेनात्मनि विन्दति श्रुत्वा वा लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अजश्चाश्रुद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगः सन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं
हृत्स्थं ज्ञानासिनात्मनः छित्त्वैनं संशयैर्योगम् अतिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। Very nice recitation, Bhagini. Some clarification. Fifth sloka, third pada, you recite. प्रकृतिं No, स्वामधिष्ठाय fifth sloka, 5. तान्यहौ वेद सर्वाणि। Okay. 12th sloka, first pada. कांक्षतः कर्मणां सिद्धिं Again recite. कांक्षतः कर्मणां कांक्षन्तः कर्मणां सिद्धिं। Yes. 15th sloka, second pada. पूर्वैरपि मुमुक्षुभिः। Who is Dirgha? Purvairapi mumukshubhihi. Okay. पूर्वैरपि मुमुक्षुभिः। 18th sloka, first pada. कर्मण्यकर्म यः पश्येत्। Huh? कर्मण्यकर्म यः पश्येत्। Yeah. Continue. कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः। Yeah. 19th sloka, fourth pada. तमाहुः पंडितं बुधाः। Last time you missed the Dirgha. 23rd sloka, second pada. ज्ञानावस्थितचेतसः। Last time Jnana, you something else you recited. 26th sloka, first pada. श्रोत्रादीनीन्द्रियाण्यन्ये। No. Srotraadinindriyanyanye. श्रोत्रादीनीन्द्रियाण्यन्ये। No. You are reciting double na. Srotraadinindriyanyanye. श्रोत्रादीनीन्द्रियाण्यन्ये। Yes. Okay, na? You got it, na? 28th sloka, first pada. द्रव्ययज्ञास्तपो यज्ञाः। Last time missed the Dirgha. Fourth pada. 28. यतयः संशितव्रताः। Missed the Dirgha. 33rd, first pada and second pada. श्रेयान् द्रव्यमयाद्यज्ञात् यज्ञायज्ञः। Sreyan drabyamayad yajnat jnanayajnah parantapa. श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। Got it? 35th sloka, first and fourth pada. अपि चेदसि No, 35th. यज्ञात्वा न पुनर्मोहम्। Last time yajna, something else you recited. Yajñatva. Okay. And fourth pada. येन भूतान्यशेषेण। Fourth pada. द्रक्ष्यस्यात्मन्यथो मयि। Drakshasyaatmanyatho mai. द्रक्ष्यस्यात्मन्यथो मयि। Okay. 37th sloka, second pada.
I think you recite from past, then it will come correctly. यथैधांसि समिद्धोऽग्निः भस्मासात् No, not bhasma. भस्मसात् Bhasmasat. यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन 38 sloka, second pada. पवित्रामिह Na, pavitra, na, pavitra, raswa. पवित्रमिह विद्यते 39 sloka, first pada. श्रद्धावान् लभते ज्ञानम् 40th sloka, first pada. अज्ञश्च श्रद्धधानश्च You recite slowly, Bhagini. Okay. Little bit slowly you recite. Now you are learning, na? Very nice you have recited. Okay. Do practice. धन्यवादः भगिनी Namo, Dhanyavada Bhagini. Namaste. Namaste Bhagini. Namaste, Agni. Om Shri Paramatmane Namaha. Shrimad Gita Atha Chaturthodhyayah Jnana Karma Sannyasa Yogah Shri Bhagavanuvacha Imau Vivasvate Yogam Proktavanahamavyayam Vivasvanmanave Praha Manurikshvakave Bravit Evam Parampara Praptam Imam Rajarshayo Viduho Sakale Neha Mahata Yogo Nashtah Parantapa स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अपरं भवतो अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेद सर्वाणि न त्वौ वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वमाधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय चतुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः
क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं प्राणं तथा परे प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति
सर्वेऽप्यते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायल्लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः विदता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एव ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् ये वै यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयै योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्दधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः छित्त्वैनं संशययोगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः Very nice recitation, Bhagini. धन्यवादः 8 sloka first pada, Bhagini. Please look at this pada. Yes. Paritranaya Now you take with them. Hmm. 12 sloka first pada. 12 sloka first pada. Kakshantah Na, Ka- kakshanta na, yes, kakshanta. yes. Kakshantah karmanam siddhim. 25th sloka third pada. 26th Bhagini. 25th. 25th, okay, third pada. Brahmagnavapare yagyam. Yagyam na, yagnam. Yagyam. Hmm. Yagyam, sorry. Bhagini. 26th sloka fourth pada. Indriyagnishu juhvati. You recite from third pada. Yes, Bhagini. Shabdadin vishayananye indriyagnishu juhvati. Now okay.
30th sloka, third pada. सर्वेप्येते यज्ञविदः Last time you recite sarve peyete. 32, fourth pada. Yes, fourth pada. एवं ज्ञात्वा विमोक्ष्यसे 35th, first pada. यज्ञात्वा Na, yaj jnatva. यज्ञात्वा No, Bhagini, you look your book. Yaj jnatva. यज्ञात्वा Ah. यज्ञात्वा न पुनर्मोहम् 42 slokas, first and second pada. तस्मादज्ञानसम्भूतम् fourth Second pada. pada. Second हृत्स्थञ्ज्ञानासीनात्मनः Again recite Bhagini, something missing I think. हृत्स्थञ्ज्ञानासीनात्मनः Okay. Okay, Bhagini. Very nice. Dhanyavada Bhagini. धन्यवादः